नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः। वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः। अत्र महामाया इति विषय गत दिने चर्चितम। कल महामाया इस विषय में हमने पूरा चर्चा किया था। अद्य महोत्साहः, महाबलः, महाबुद्धिः, महावीर्यः, महाशक्तिः, महाद्युतिः इत्यादि नामानि पश्यामः। इत्यादि नाम को देखते हैं। अधुना महोत्साहः इति। महा उत्साहः सरलम अस्ति नामार्थम। नामार्थम सरल रूपेण ज्ञायते, सरल रूप से जान पड़ता है। महा बहुत बड़ा, बहुत ज्यादा। उत्साहः, उत्साहः अस्ति इति। उत्साह इति शब्दं वयं तत्र किमर्थं प्रयोगं कुर्मः? किमपि कार्यं कर्तुं संपूर्ण ऊर्जा अस्ति चेत् उत्साहः इति। कुछ कार्य करने के लिए बहुत ऊर्जा है तो बहु ऊर्जा अस्ति, बहु शक्ति, पूर्ण शक्त्या, पूर्ण शक्तिं तत्र तस्मिन् कार्ये स्थापयति चेत् ओ उत्साहशीलः इति। यदि स्वल्पं शक्तिं स्थापयति चेत् बलात् करोति, थोड़ा बलपूर्वक कर रहा है, किंचित किंचित अधिकं बलेन करोति, स्वेच्छया न करोति इति भासते। कोई कार्य दिया गया, एतत् उत्थाप्य दूरं गच्छतु इति नयामः चेत् संपूर्ण शक्तिं न समर्पयति, तदर्थं पूरा शक्ति को नहीं समर्पण करता, तर्हि तत्र अल्प उत्साहः नास्ति इति उच्यते। यदि किंचित कर्तव्यम् इति अस्ति, यथाशक्ति क्रियते, तर्हि किंचित् उत्साहः अस्ति, बहु नास्ति इति। पुनः यदि पूर्ण शक्तिः, यदि अल्प लघु बालकः अस्ति, पंचमवर्षीयः बालकः अथवा पंचम मास्तु 10-वर्षीयः बालकः कृषिक्षेत्रे स्थित्वा तत्र तत्र अहं मृत्तिकायाः समीकरणं करोमि इति आयुधं स्वीकृत्य तिष्ठति। 10 वर्ष के बालक आयुध को लेकर पूर्णतया बलात् सह प्रहारं कुर्वन् अस्ति, मृत्तिकायाः ऊपर, मिट्टी के ऊपर प्रहार कर रहा है 10 वर्ष का बालक। ओ एषः तु उत्साहशीलः इति तद्। श्रूयते खलु? सम्पर्कः नष्टः मध्ये। आम्, इदानीं श्रूयते। तादृशः उत्साहशीलः इति उच्यते खलु। पुनः अन्यत् किमपि उदाहरणम् अस्ति वा? कोई और उदाहरण उत्साहशीलः इति। उत्साहः यथा 10-वर्षीयः बालकः, तस्य मनसि अस्ति एतत् कृषिकार्यं बहु सम्यक् भवति, तर्हि सः एकम् आयुधं स्वीकृत्य कुर्वन् भवति उत्साहेन। तस्य शरीरे तत्र पूर्णतया आर्द्रं भवति, स्वेदेन स्वेट हो जाता है, इससे पसीना पसीना हो जाता है, फिर भी वह कर रहा है, संपूर्णं बलं स्थापयति तस्मिन् कार्ये, उत्साहः इति वदन्ति। एतादृशम् अन्यत् किमपि अस्ति वा कार्यम्? इत्युक्ते सम्पूर्णं बालः अस्ति, सः एतत् सर्वं कर्तव्यं, तस्य एतत् सर्वं सामर्थ्यम् अस्ति इति कोऽपि न चिन्तयति। इतना सामर्थ्य है, ये सब कुछ उसका करना है, एतावत् सः कर्तुं शक्नोति इति कस्यापि विश्वासः न भवति। कोऽपि न वदति तत् कार्यं करोतु इति, तथापि स्वयमेव स्वशक्तिं, पूर्णशक्तिं स्थापयति इति अर्थः। तदा उत्साहः इति। यदा किमपि
बुद्धिपूर्वकमपि किमपि रिसर्च् इत्यादि विषये सम्पूर्णं शक्तिं संस्थाप्य दूरं दूरं गत्वापि विषयान् सङ्गृह्णाति। ओ महा उत्साही अस्ति इति वदन्ति। कदाचित् किमपि कार्यं साधयितुं, कोई भी कार्य साधनार्थं, यथा किमपि एकं फिल्म् निर्माणं कर्तव्यं, शार्ट् फिल्म् अथवा बहु बृहत् फिल्म्, अस्माकं समीपे किं किम् अस्ति, तस्य किं किं कर्तुं शक्यते इति यद्यत् पासिबल् अस्ति तत् सर्वम् उपयोगं कर्तुं प्रयासः क्रियते, श्रमः क्रियते चेत् उत्साहः अस्ति इति अस्ति। तथा अन्य अन्य कार्येषु सर्वेषु कार्येषु भवन्ति। यथा गृहे गृहिणी अस्ति, गृहिण्याः उत्साहः भवति, अहं कियदपि किं भवतु कष्टं भवतु, अहं सर्वं कार्यं कर्तुं प्रयासं करोमि इति करोति चेत् तत्र एकम् उत्साहः, उत्साहेन कार्याणि सिद्ध्यन्ति। निरुत्साहः भवति चेत् एकं लघुकार्यमपि बहु पीडावत् भासते। तर्हि उत्साहः इति शब्द से सामान्य अर्थम वयम एवं जानीमः, ऐसा हम जानते हैं उत्साह शब्द का सामान्य अर्थ। अधुना कोशे द्रष्टुम अवसरः अस्ति, कोश में देखने का अवसर है। गतदिने माया इति दृष्टं महामाया महामायः इति। अधुना महो उत्साहः इति शब्दं पश्यामि। उत् इति उपसर्गपूर्वकं तत्र साः इति किमपि अस्ति। उत्साह, उत् इत्युक्ते उपर, उपरि इति। साः इति शब्दस्य किमर्थं पश्यामः। उत्साहः मूलम् उत्साहोऽध्यवसायः स्यात्, सवीर्यमतिशक्तिभाग्, कपटोऽस्त्रीव्याजदम्भो, अपधश्यच्छ छद्मकैतवे इति किमपि अमरकोशे अस्ति। उत्साहः अध्यवसायः इति अस्ति। अधि अवसायः इत्युक्ते क्रिया इत्येव अस्ति। राजशक्तिः, उत्साहो नाम राजशक्तिः इत्यपि एकः अर्थः अस्ति। षड्गुणाः शक्तयस्त्रिस्रः प्रभावोत्साह मन्त्रजाः। राजस्य शक्तयः त्रयः शक्तयः भवन्ति, तीन शक्तियां होते हैं, प्रभावः, उत्साहः, उत्साह मंत्रजाः। क्षयः स्नानञ्च वृद्धिश्च त्रिवर्गो नीतिवेदिनाम् इति अत्र अग्रे अस्ति। उत्साह शब्दस्य विषये केचन अंशाः सन्ति, पठामः। उत्साहः उत्सह इति अस्ति। उद्यमः क्रिया इत्यर्थः। उद्यमः, उद्यमः इत्युक्ते करने वाला, क्रिया किया जाने वाला। उद्यमः, उद्योगः, जॉब इति वदन्ति खलु, तादृशम् उद्यमः। तत्पर्यायः अध्यवसायः, उसके पर्यायवाची शब्द अध्यवसायः इति अमरः सूत्रं मेदिनि। कल्याणम् इत्यपि भावविशेषः। कल्याणम्, उत्साहेन किं भवति, कल्याणं भवति इति शब्दरत्नावली। यथा साहित्यदर्पणे तृतीय परिच्छेदे रतिर्हासश्च शोकश्च, रतिर्हासश्च शोकश्च, क्रोधोत्साहौ भयं तथा जुगुप्सा विस्मयश्चेत्थमष्टौ प्रोक्ता शमोऽपि च इति। केचन तत्र स्थायी भावः इति वदन्ति। रतिः इति यथा श्रृंगाररसः इति वदन्ति खलु, श्रृंगाररस के स्थायी भाव रति, रति श्रृंगार रस इससे होता है। हासः हास्य रसं भवति एतस्य। शोकः, शोके शोकस्य करुणरसं भवति, शोक से करुण रस उत्पन्न होता है। क्रोधः, क्रोधेन भयानकं तत्र भयरसम् उत्पद्यते, भय रूपी रस उत्पन्न होता है। उत्साहेन वीररसम् उत्पद्यते।
तत्र भयं तथा जुगुप्सा जुगुप्सा इति बीभत्स्येन उत्पद्यते बीभत्स्यं विस्मयः आश्चर्यम् इति अद्भुतरसः एतत् अष्टौ प्रोक्ता शमोऽपि च शमः इति शान्तिः नवमः शान्तिः इति एते भवन्ति उत्साहः अपि एकं भावविशेषः एक भावविशेषः केचन भावाः सन्ति अलग अलग भाव है रतिः इति भावः अस्ति यत् रतिः प्रीतिः इति वदन्ति तत्र रतिः इत्युक्ते आसक्तिः इत्येव अर्थः अस्ति रतिः रतिः तत्र स्त्रीपुरुषयोः आसक्तिः भवति सोऽपि रतिः इति उच्यते अथवा परमात्मनि आसक्तिः भवति रतिः इति उच्यते तादृशं रतिः तत्रापि रतिः बहु तद्विषये बहु प्रकारं भवति तद्विषयेपि चिन्तनीयं भवति हासः इति एकं द्वितीयः भावः हासः यदा सन्तोषः भवति तदा यः भावः भवति हासः शोकः इति दुःखे शोकः क्रोधः क्रोधस्यापि द्वैविध्यं भवति यत् एकं अनुकूल क्रोधः प्रतिकूल क्रोधः इति हमारे लिए कुछ अनुकूल क्रोध होते हैं कुछ प्रतिकूल क्रोध होते हैं अनुकूल क्रोधः धर्म सहितः यः क्रोधः भवति धर्मयुक्तः सः क्रोधः अनुकूलतां ददाति धर्म विरुद्धं यद् भवति तत्तु प्रतिकूलतां ददाति क्रोधः तर्हि धर्मसहितं क्रोधः किं धर्मविरुद्धं किम् इत्यपि चिन्तनीयं यदा धर्ममार्गे गच्छामः तदा यः क्रोधः भवति सः अनुकूलः भवति नो चेत् प्रतिकूलः भवति इति पुनः उत्साहः एतत्तु वीररसस्य कारणमस्ति पुनः भयमपि एकः भावः जुगुप्सा अत्रापि भयमपि आवश्यकं सर्वेषां कृते भयं विना जीवनं न भवति अतः जुगुप्सा त्यक्तुम् इच्छा अथवा अन्यभावः जुगुप्सा विस्मयः च इतः अष्टौ एते अष्ट पुनः शमः इति शान्तिः इति अन्तिमः एवं ध्रुवकविशेषः तल्लक्षणं यत् उत्साहः स्यात् रसे हास्ये ताले केन्दुकसंज्ञके वशवृद्धिकरः करः पादैः त्रयोदश मिताक्षरः उत्साहः स्यात् रसे हास्ये ताले केन्दुकसंज्ञके वशवृद्धिकरः वशकरः वृद्धिकरः पादैः त्रयोदश मिताक्षरः इति किमपि संगीत दामोदरः इति कश्चन वदति तस्य संगीतविषये किमपि अस्ति वा इति अहं न जानामि यथा अत्र तालः इति शब्दः अस्ति ताल शब्दः है रस शब्द है 13 मिता अक्षरों के शब्द हैं 13 अक्षरों के पाद वशवृद्धिकरः किमपि उत्साहः इति संगीते किमपि उच्यमानम् अस्ति इति चिन्तयामि अस्तु अत्र लक्ष्यम् अस्ति वा आसक्तिर्जायते वा यथा दीर्घं विस्तारः अस्ति चेत् केषाञ्चन आसक्तिः न भवति अतः पृच्छामि उत्साहः वाचस्पत्यम् इति एकः कोशः तत्र किम् अस्ति उद्यमे उत्साह शब्दः अस्ति अध्यवसाये अधि अवसायः इति उस कार्य में कर्तव्य कृत्येषु कर्तव्य कृत्य में उत्साह होता है कर्तव्य कृत्येषु स्थिरतरे प्रयत्ने कर्तव्य कृत्येषु कर्तव्य क्रियाओं में स्थिरतरे प्रयत्ने स्थिर रूप होकर प्रयत्न करना स्थिरः भूत्वा प्रयत्नः यत् क्रियते तत्तु उत्साहः इति मह्यम् एकं तत्र एकं दर्शयामि एवमेव कक्षामध्ये किं दर्शयामि पश्यन्तु एको ओ अधुना गतं प्रायशः
तत्र मम पुत्रः अस्ति खलु, तत्र स्थित्वा शयनं कुर्वन् अस्ति खलु, दृश्यते वा? आम् दृश्यते वा? आम् बहु दृश्यते। ध्यानेन शृणोति अत्र मुखं संस्थाप्य। मम दृष्टिः तत्र गता चेत् आम् हम्म, आम् बालकः बहु किञ्चित् कालात् पूर्वं हसति स्म किमपि शृण्वन् शृण्वन्। हम्म, आम् एवमेव दर्शितवान् मध्ये। यथा मनसि आगतम् अतः उक्तवान्। हम्म, आम् विषयादन्तरं जातम् इति अस्ति चेदपि, यथा अस्माकं मनः सम्पूर्णविषये पूर्णमग्नः न भवति खलु, तदपि ज्ञातव्यम्। सा ध्यानेन शृणोति सः, अत्र पश्यति, अत्रैव पश्यति, मामेव पश्यति, एषः किं वदति इति। भगवत् सृष्टिः कथमस्ति, किन्तु वस्तुतः अहं पिता नास्मि, वस्तुतः पिता परमात्मा एव अस्ति। अहम् एकं नेत्रं न रचयितुं समर्थः, एकं हस्तं पादं किमपि रचयितुम् असमर्थः अस्मि खलु, कुछ भी रचना करने के लिए मैं असमर्थ हूँ। तथापि मम पितृशब्दः मयि प्रयोगः भवति। यथा मम अन्तः विद्यमानम् एकं कणमपि अहं न रचितवान्, यत् येन कणेन सह तत्र तस्य जन्म अभूत्, तस्यापि रचना मया न क्रियते। कस्यापि एकस्य कणस्यापि रचना मया न क्रियते। तथापि अहं पितृतुल्यः इति तत्र भारतीयं नास्ति, एतत्तु संपूर्ण जगति अस्ति। संपूर्ण जगत में, संपूर्ण दुनिया में पिता शब्द जिसके लिए प्रयोग करते हैं, सह तो किंचिदपि रचनां न करोति, निमित्तमात्रं भवति। निमित्तमात्रं भवति, तदर्थं पिता इति शब्दः प्रयोग्यते। वस्तुतः पिता तु परमात्मनः कृते एव प्रयोक्तव्यम् अस्ति। स एव पिता अस्ति, स एव रचनाकर्ता अस्ति। किन्तु संपूर्ण जगत् संस्कृतिः यदस्ति, यत् स्वाभाविकमस्ति, तदेव जगति सर्वत्र संस्कृतमस्ति। अतः एव माता पितरौ तत्र भगवत् सदृशं तत्र चिन्तनीयम् इत्यादि अस्ति खलु। अस्तु, प्रकरणात् स्मरामि एवमेव। तत्र उत्साहः मन्त्रमूलं स्यादिति, मन्त्रमूलं स्यादिति नोति विदां मतम्। अत्र किमपि स्क्रीन् शेर् करोमि चेत् सुलभं भवति भवताम्। उत्साहो मन्त्रमूलं स्यादिति नोति विदां मतम्। मंत्र मूलम भवेदिति, उत्साह मंत्र से आना चाहिए। न हाँ? दृश्यते, स्क्रीन शेयर न दृश्यते। भवतु, चिंता नास्ति। आम् प्रभु शक्तिर्मंत्र मूला, प्रभु शक्ति ही मंत्र मूला। प्रभु के शक्ति मंत्र से आता है, मंत्रेण एव प्रभु शक्ति ही मूला, मंत्र मूला। तस्मादुत् तस्मादुत्साहवान भवेत्। तस्माद, उसी से ही उत्साहवान होता है प्रभु। मंत्र मूला इत्युक्ते मंत्रम नाम केचन तत्र उत्साहं वर्धयन्ति, अवश्यं तत् तादृशम् अस्ति। इत्युक्ते राज्ञां गुणविशेषे, राजाओं के गुण विशेष है। चारेणोत्साह योगेन क्रिययैव च कर्मणाम्। चारेण उत्साह योगेन क्रिययैव च कर्मणाम्। मनुस्मृतौ अस्ति, उत्साह योगेन क्रिययैव कर्मणाम्। तत्र चारेणोत्साह योगेन सम्यक् उत्साहः भवेत्, कर्मणां कार्येषु उत्साहः सम्यक् भवेदिति। नीता विवोत् साह गुणेन संपत्। कल्याणे, कल्याणमस्ति चेत् उत्साहः इत्यपि उच्यते। सूत्रे मेदिनी कार्यारंभेषु संरंभः
स्थेयानुत्साह उच्यते। कार्यारंभेषु, कार्य आरंभ में संरंभः सम्यक् स्थितिः अस्ति चेत् स्थेय तद अग्रे तिष्ठति चेत् उत्साह उच्यते इति किमपि अस्ति। उक्तलक्षणके वीररसस्य स्थायी भावे, वीर रस के स्थायी भाव जो होता है उसको उत्साह कहते हैं। स्थायी भावाः इति भवन्ति, यथा तत्र श्रृंगार हास्य करुण रौद्र वीर भयानक भीभत्स अद्भुत शांत रसाः इति नवरसाः, नव रस होते हैं। नव रसों के नव स्थायी भाव होते हैं। श्रृंगार इति इत्यस्य स्थायी भावः एकः भवति रतिः। हास्यं तस्य एकः भवति, अहं न स्मरामि, एकवारं पश्यामि, एकवारम् अत्रैव पश्यामः। स्थायी भावः नवरसाः, नव रसों के नव भाव होते हैं, नव भावाः भवन्ति। अत्र अस्ति, तदेव अस्ति। शृंगाररसस्य रतिः इति स्थायी भावः, एक रति जैसा भाव होता है श्रृंगार रस के। हास्य रसस्य हसी, हासः इति हिहिहिहि इति एकः भावः। शोक रसस्य दुःखं, करुणः, करुणायां दुःखं भवति। पुनः रौद्रं, रौद्र रसस्य क्रोधः इति, रुद्रः इति यः अस्ति तस्य क्रोधः भवति। वीररसस्य उत्साहः भवति। भयानक रसस्य भयं भवति। बीभत्स रसस्य जुगुप्सा घृणा। पुनः अद्भुत रसस्य विस्मयः। शांत रसस्य निर्वेदः शान्तिः वैराग्यम् इत्यादि अत्र अस्ति। एवं तत्र नवरसानां नवस्थायी भावाः सन्ति, नवस्थायी भावः। अस्तु, अधुना मम गृहे गौः आगतः, गाय आ गया। गवे गृञ्जनकं ददाति, मम धर्मपत्नी तदेव गृञ्जनकं खादति गौः। मम दूरवाण्यां बहु कल्मषः आगतः, अतः सम्यक् न शुद्धमस्ति। गृञ्जनकं खादति गौः। अत्र पुत्रः अस्ति, अत्र गौः अस्ति। साक्षात् आगच्छति चेत् किं करोति पुत्रः, गौः किं करोति न जानामि। अतः उत्थितवान् मध्ये। विश्रांतिः प्राप्ता, कोई यार विषय में आ गए। अधुना कुत्र अस्ति? किं पठन्तः आसन्, क्या पढ़ रहे थे? रस, अधुना शांति रस। उत्साहः, स्थायी भावः एकः। तत्र उद्यममात्रे मंदोत्साहः कृतो अस्मि मृगयापवादिना माधव्येन। मंदोत्साहः कृतोऽस्मि मृगया अपवादिना माधव्येन इति किमपि अस्ति। मुक्तसंगो अनहंवादी धृत्युत्साह समन्वितः इति तत्र कस्मिन् अध्याये अस्ति गीतायां पूर्णश्लोकः? मुक्तसंगोऽनहंवादी धृत्युत्साह समन्वितः इति आगच्छति गीता में। ये एक अच्छा गुण कहते हैं उत्साह को। उत्साहः एकः उत्तमः गुणः इति उच्यते। कस्मिन् अध्याये अस्ति इति द्रष्टव्यम्। मुक्तसंगो अनहंवादी धृत्युत्साह समन्वितः। अन्विषन् अस्मि। सिद्ध्योर निर्विकारः कर्ता सात्विक उच्यते। एतद् 18 अध्याये अस्ति। 18वां अध्याय में एवं यहाँ ऐसा कहा गया है कि कथम कर्ता सात्विकः कर्ता कहाँ, सात्विक कर्ता कौन है? सत्व कर्म यह करोति कार्यम सर्वेपि कुर्वन्ति, सब लोग कर्म करते हैं। उसमें सात्विकः कर्ता, शुद्धः कर्ता कः भवति? शुद्ध कर्ता कौन होता है? मुक्त संगः, संग रहित। प्रियम अप्रियम इति, यथा प्रिये रागः अप्रिये द्वेषः इति यस्य न भवति, जिसको प्रिय में राग
अप्रिय में द्वेष नहीं होता है। सः मुक्त संगः इति, संग रहितः, मुक्त संगः अनहंवादी, अहम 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 इति न यः वदति, यः न वदति, मैं करता हूँ, अहं करोमि इति व्रथाभिमानी न भवति, व्रथा अभिमानी नहीं होता है। धृति उत्साह समन्वितः, धृति धैर्यं किंचित सहन शक्तिः अस्ति, पुनः उत्साह समन्वितः, उत्साहः अस्ति, सिद्ध्य सिद्ध्यो समो भूत्वा, सिद्धि हो कार्यं सिद्धं भवतो तथापि समानः भवति, तब भी ठीक रहता है। कार्यम असिद्धम अस्ति चेदपि, कार्य सिद्ध हो गया तो भी समान भाव, कार्य असिद्ध हो गया तो भी समान भाव। किंतु राजसिक कर्तृः वदन्ति, सिद्धि में सिद्ध हो गया, कार्य सिद्ध हो गया, संपूर्ण खुशी हो गया, संपूर्ण संतोष। कार्यम असिद्धम जातम संपूर्णं दुःखम इति भवति, तत्तु सात्विक कर्ता न भवति इति अत्र उच्यते। इत्युक्ते एकं सद्गुणः अस्ति, उत्साहः, एतत् भवेत् सर्वेषाम् अन्तः, सर्वेषु कार्येषु भवेत्। अधुना गृहेषु किं किं कार्यम् अनिवार्यमस्ति, कर्तव्यरूपेण आगतं किमपि कार्यं, तत्र कार्येषु घृणा न भवितव्या, कार्यों में घृणा नहीं होना चाहिए, कार्येषु उत्साहः भवेत्। यथा किमपि कार्यमस्ति गृहे, अधुना मम जीवने अनुभवं पश्यामि चेत्, अधुना बालकः यदा जन्म प्राप्नोति, बालकों के जन्म जब हो जाता है, पूर्वं यद्यत् कर्म वयं कर्तुं उत्साहः न भवति स्म, उत्साह नहीं होता था, तेषु कर्मसु अधुना उत्साहः स्वयं आयाति, कभी कभी स्वयं आ जाता है। किमर्थम्? उद्देश्यमस्ति, एकं पुत्ररक्षणम् अथवा तस्य शिशोः आरोग्य संरक्षणम् एकम् उद्देश्यं भवति। तद् उद्देश्यमस्ति चेत् उत्साहोऽपि वर्धते, उत्साह भी बन जाता है। ये यदा उद्देश्यमेव नास्ति तदा उच्यते पाकं करोतु, भोजनं निर्मातु इति उच्यते चेत् उद्देश्य ही नहीं होता है, भोजन बनाओ ऐसा कहते हैं, तर्हि अय्यो निर्माणं कर्तव्यं वा इति भवति। यदा पुत्रः भवति तस्य सन्तोषः इति एकम् उद्देश्यं मनसि आगच्छति, तर्हि किं भवति, उत्साहः स्वयम् आयाति, मातुः इति एवम् अस्ति खलु, तत्तु सर्वदा भवेदिति, सर्वदा वह उत्साह होना चाहिए, सर्वेषु कार्येषु भवेदिति, कर्तव्य कर्मसु उत्साहः अवश्यं भवेत् इति वाचस्पत्यकोशः अपि एवं वदति। इच्छा प्रवृत्तिः क्रियाशक्तिः इति वदन्ति। राजस्य त्रिविध शक्तिः, प्रभुशक्ति, मंत्रशक्ति, उत्साह शक्ति इति त्रिशक्तयः सन्ति। स्थिरबुद्धिः, अध्यवसायः, निश्चयः, निश्चय करना ही उत्साह होता है। वीर रसस्य स्थायी भावः, उत्साहः नाम सूत्रः इत्यपि वदन्ति। सूत्रः इत्युक्ते धागा इति हिंदी भाषायां, धागा। एनर्जी, inclination, desire, do not dump my energy, किमपि अर्थः अस्ति, एनर्जी इत्येव पूर्ण शक्तिः इति उत्साहः। एषः तु महोत्साहः अस्ति, सः तु यत् कर्म करोति तत्तु उत्साहेन करोति, अथवा तादृशम् अस्ति। उत्साहः, महोत्साहः जगति यज् जायते तत्तु पूर्णशक्तिना न जायते वा, निरन्तरं एनर्जी फ्लो अस्ति जगति, एनर्जी फ्लो इति। एकदा सृष्टि स्थिति लय निरन्तरं भवति। यथा अस्माकं स्थितिः कथं भवति, हम कैसे होते हैं, ओ अहं तु अधुना शयनं करोमि, रेस्ट इति स्वीकरोमि, रेस्ट मध्येपि कार्यं भवति वा न वा? अहं रेस्ट करोमि, रात्रौ निद्रां करोमि, मम जीवकोशाः वर्धयन्ति, तस्मिन् काले मम मांसखण्डाः वर्धनं प्राप्नुवन्ति, करेक्शन्स डालते हैं, तस्मिन् कालेपि कार्यं चलति। तत्तु कस्य अस्ति, कश्चन शक्तिः अस्ति,
तेन भवति इति महोत्साहः महाबलः बलः इति शब्दस्यापि कोशे पश्यामः बलशब्दं वयं जानीमः बल बल बलभद्रः इति नीलाम्बरो रौहिणेयस्तालाङ्गो मुसलीहली संकर्षण सीरपाणिः कालिन्दी भेदनो बलः इति एकत्र बलभद्रः इति वदन्ति बलभद्र को बल शब्द से कहा गया है बल इति शब्द से सेना इत्यपि अर्थः अस्ति सेना को भी बल कहता है महासेनः इत्यपि एतस्य नाम अस्ति स्मरन्ति वा महासेनो महाक्षो मरुड एवं किमपि आगच्छति महासेनः इति महत् सैन्यं सैन्य इत्युक्ते बल शब्दस्य सैन्य सेना इत्यपि अध्वनीनोध्वगोध्वन्यः पान्थः पथिक इत्यपि स्वाम्यमात्य सुहृत् कोशः राष्ट्रदुर्ग बलानि च राष्ट्रदुर्ग दुर्ग बलध्वजिनी वाहिनी सेना समानार्थक शब्दाः बल ध्वजिनी ध्वजिनी वाहिनी इत्यपि शब्दः अस्ति वाहिनी यत् वहति वहन करता है उसको वाहिनी कहते हैं उसको भी सेना सेना पृतना अनिकी अनिकिनी चमू चमू इत्यपि यथा भगवद्गीतायां चमू इति शब्दः आरंभे आगच्छति पहले चमू मतलब सैन्यः वरूथिनी बल सैन्य चक्र अनिका अनिका इति अनिक शब्दः अपि भगवद्गीतायाम् आगच्छति तत्र किं कुर्वति सञ्जय दृष्ट्वा तु पाण्डवानीकं दृष्ट्वा पाण्डवसैन्यं दृष्ट्वा इति आगच्छति खलु अनिका इति शब्दः तत्र अनिक शब्द ये सब सैन्य शब्द के समानार्थक शब्द हैं तत्र सेना इति अस्ति पुनः सामर्थ्यम इत्यपि बल शब्द से अर्थः सामर्थ्य के लिए भी बल शब्द है तस्य समानार्थक शब्दाः सामर्थ्य के लिए द्रविण तरस सरस बल शौर्य द्रविण तरस सरस शौर्य स्थामन सुष्मा शक्ति पराक्रम प्राण इत्यादि शब्दाः सन्ति पराक्रम प्राण इत्यादि बल शब्द एक और अर्थ है काकः इत्यपि अस्ति काकः स्थौल्य सामर्थ्य सैन्येषु बलं न काक सीरिणोः काक करट अरिष्ट बलिपुष्ट सकृत् प्रज ध्वंस आत्मघोष परभृत् बलिभुज वायस इत्यादि काक इति शब्दः अपि बल इति शब्देन उच्यते स्थौल्यं मोटापन स्थौल्य स्थूल होना एतदपि बल इति उच्यते इत्युक्ते मोटा इत्युक्ते बल दष्टपुष्टम् इत्यर्थः स्थूलं नाम शब्दकोशे किं शब्दकल्पद्रुमः वदति कविकल्पद्रुमः तत्र बालयते धर्मं धीरः बालयते धर्मं धीरः जीवने दाने धान्याविरोधे धान्य अविरोधे जीवने बालः बलः धनस्य भावो धान्यं धन के भाव को धान्य कहते हैं समृद्धिस्तस्य अवरोधः समृद्धि तस्य अवरोधः धान्य धनस्य धन के भाव को धान्य कहते हैं यथा धनम धनस्य भावः धान्यम समृद्धि तस्य अवरोधः वह हो तो समृद्धि होता है प्रतिबंधः धान्य विरोधः धान्य विरोध होता है तो प्रतिबंध होता है एवं बलति पुण्यहीनम पुण्यहीनम विधिः पुण्यहीनस्य समृद्धिं प्रतिबध्नाति इत्यर्थः बलति पुण्यहीनम विधिः विधिः पुण्यहीन के समृद्धि को बंधन करता है समृद्धि होने नहीं देता है धान्यादि उसको नहीं होता है
सम्यक् रूपेण न भवति इति। पुण्यहीनस्य समृद्धिं प्रतिबध्नाति। अयमर्थो अन्यैर्न मन्यते। बलत्यन्नेन लोकः। अन्नेन बलति। लोक अन्न से बलित होता है, मतलब बलयुक्त होता है। अन्नमेव बल कारणम् इति अत्र वदन्ति दुर्गादासः इति कश्चन। बलते विपक्षान् हन्ति इति। हननार्थे अपि विपक्ष को बलन करता है, हनन करता है, इसीलिए सैन्यम् इति अर्थः। अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितम्। अस्माकं बलम, अस्माकं सैन्यम अपर्याप्तम, हमारा सैन्य पर्याप्त नहीं है। बलम भीमाभिरक्षितम बलम, भीम से रक्षित बल जो सैन्य है। अत्र भगवद गीतायां बल शब्दः सैन्यार्थं प्रयुक्तः अस्ति। स्थौल्यम् इति सामर्थ्यम् इत्यादि अस्माभिः दृष्टम्। इत्यष्टाविंशतिर्बलनामानि, 18 बल के नाम हैं। महः, सूक्ष्म, ऊर्जः, ऊर्जा इत्यपि एकम, पराक्रम, प्राण, ऐसे बहुत सारे 28 28 बल के अलग अलग नाम हैं। इति वेद निर्घंटो, वेद निर्घंटो में ऐसा है। पूजितम ह्यशनम नित्यम बलमूर्जिंच यच्छति। तत्तु गर्भस्थ बालकस्य षष्ठे मासी भवति। किम गर्भस्थ बालकस्य षष्ठे मासी, छठा मास में बल आता है, एवं किमपि अस्ति। पूजितं ह्यशनं नित्यं बलमूर्जञ्च इति सुखबोधः। सुखबोधः षष्ठमासे बलम् आगच्छति बालकस्य इति। गन्धरसः रूपम् इति मेदिनी। शुक्रम् इत्यपि वदन्ति, यत् वीर्यम् अस्ति पुरुषस्य अन्तः, तदपि बलम् इति उच्यते। तत् बलम् अस्ति, तत् तस्य धारणं सम्यक् अस्ति चेत्, ब्रह्मचारी अस्ति चेत् तस्य बलं वर्धते इत्यपि वदन्ति। उत्साहः इति यथाः सुश्रुतः। धातूनां यत् परं तेजस्तत् खल्वोज त्रदेय बलमित्युच्यते। धातूनां वपुः शरीरम् इति तत्र वदन्ति। ईदृशो वै प्रभवो अस्य बलमस्यास्तीति बलयुक्ते बहु अस्ति। सद्यो बलहरास्त्रीणि, ओ सद्यो बलहरास्त्रीणि, तीन तीन चीज तुरंत बल को नाश करते हैं। यह तीन चीज हमारे बल को नाश करते हैं। अध्वनम मैथुनम ज्वरः इति। अध्वनम इति शब्द से अर्थम न जानामि। मैथुनम, मिथुन होना, वो भी बल को नाश करता है। मैथुनम स्त्री पुरुष संबंध तत्र, अथवा मैथुनम इति यत् भवति, तेनापि बलम बलहारम सद्यः भवति, तुरंत हो जाता है, बल नष्ट तुरंत हो जाता है। ज्वरः, ज्वरः आगच्छति चेत् मनोज्वरः, शरीरज्वरः इति। पुनः अध्वानम, अध्वानम इति शब्दस्य अर्थं ज्ञायते वा? सद्यो बलकरास्त्रीणि, तीन तीन चीज तुरंत बल को देते हैं। सद्यो बलकरास्त्रीणि बाल बालभ्यंग बालाभ्यंगम सुभोजनम, बाल अभ्यंग, बाल छोटे, अभ्यंग, अभ्यंग स्नानं सद्यो बलं प्रयच्छति, शीघ्रं बलं ददाति। बालाभ्यंगम सुभोजनम, उत्तमं भोजनम। पुनः अन्यत् किमस्ति अहं न जानामि। ये तीन बल को देते हैं। यथा तैलेन स्नानं कुर्मः चेत् शरीरे लेपनं कृत्वा सद्यः तुरंत शीघ्रं बलम् आयाति। सद्यो बल करास्त्रीणि बालाभ्यंगम सुभोजनम, अच्छा भोजन। सद्यो बल हरास्त्रीणि, तुरंत तीन चीज बल को हरण करते हैं। सद्यो बल हरास्त्रीणि अध्वनम अध्वानम मैथुनम ज्वरः। अध्वानम इति शब्द से अर्थम कोऽपि वक्तुं शक्नोति वा? कोई ढूंढ कर बता सकता है क्या? अध्वानम, अध्वानम मैथुनम ज्वरम, मैथुनम मिथुन होना, तत्र ज्वरः इति।
तर्हि तस्यापि एकं क्षम्यताम् बल क्षम्यताम् अध्वानम् अहमपि सम्यक् न जानामि अद्य सम्बन्धः नास्ति अद्यः शीघ्रं बलम् आयाति शीघ्रं बलम् आयाति एकवारं पश्यामः एवं चिन्तयामः चेत् बहु आम् सम्यक् न ज्ञायते एकवारं कोशे कुत्रापि अहम् अत्रैव पश्यामि एकवारं मम स्क्रीन् शेर् न अस्तु भवति खलु बहवः स्क्रीन् शेर् अपि दूरवाण्योः करोमि चेत् सम्यक् बहवः वरं भवति अस्तु दृश्यते खलु दृश्यते वा न न स्क्रीन् किमपि न दृश्यते न दृश्यते किमपि न दृश्यते अस्तु उद्योगी आसीत् किन्तु अहं किमपि न दृश्यते पुनः प्रयासं करोमि अधुना न दृश्यते अधुना किमपि दृश्यते वा अस्तु भवतु अधुना अध्वानम् सर्वथा इति न अहमेव दृश्यते अन्विषामि अध्वानम् आम् नो रिजल्ट् रिच्ड अध्वान इति शब्दस्य अस्ति अध्वान इति शब्दः न लभ्यते ओ लब्धम् अध्वानं नाम अट्टरिंग नो साउंड साइलेंस बिकम साइलेंट इति किमपि अस्ति अहं न जानामि किमर्थम् अध्वानम् इत्यस्य अन्ये अपि अर्थाः स्युः अलग भी अर्थ हो सकते हैं अध्वानम् मैंने ये ऐसे चैट जीपीटी में देखा तो अध्वानम के लिए बोल रहा है डिफिकल्ट जर्नी लॉन्ग डिस्टेंस ट्रैवल्ड जर्नी ट्रैवल ऐसा बता रहा है ओहो लॉन्ग ड्राइव हाँ प्रयाणः इति भवितुम् टॉयल अर्हति टॉयल और फटीग फ्रॉम आम् ट्रैवलिंग आम् एतत् आम् सर्वं अज़्वन सत्यो बलहराः अविस्तो त्रीणि क्षम्यताम् अज़्वन अविस्तो बेहोशोयम रोड अध्वन संस्कृत भाषायाम् अज़्वन अविस्तो भाषायाम् मार्गम ओ तदेव अर्थम् अस्ति मार्गः ट्रावेल् इति वक्तुं शक्यते आम् प्रयाणम् अध्वानम् आम् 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 अध्वानं आम् मैथुनं ज्वरः आम् इति बलहरास्त्रीणि बलकारक औषधं यथा गारुडे बलकारकम् औषधं किमपि गरुडपुराणे अस्ति शिवा आमलकचूर्णं वै मधुना उदकेन वा आमलकचूर्णम् इत्युक्ते तत्र किं वदन्ति इंग्लिश भाषा हिंदी भाषायाम् आंवला इति आंवला का चूर्ण को मधुना उदकेन वा मधु से या मधु नाम तत्र हनी के साथ अथवा उदकेन पानी के साथ या हनी शहद के साथ आमलक चूर्णं वै बलानि कुर्यान् नासाय प्रत्युषे भक्षणं शिव बलानि कुर्यान् नासायाः प्रत्युषे भक्षणं शिव इत्युक्ते नासायाः बलानि कुर्यात् बलं ददाति प्रत्युषे इत्युक्ते प्रातः काले भक्षणं शिवाय उच्यमानम् अस्ति एतत् गरुडपुराणे परिभाषक बलानि यथा विद्याभिजन मित्राणि वृद्धि सत्वधनानि च तपस्सहाय वीर्याणि दैवञ्च दशमं बलम् एवं 10 बलानि सन्ति 10 बल है एकं बलं किमस्ति विद्या इति एकं बलम् अस्ति विद्या एक बल है पुनः भजनम हाँ अभिजनम विद्या अभिजनम अभिजन एक बल है आसपास के लोग जो रहते हैं वो भी हमारे बल हैं यदि ते दुर्बलाः भवन्ति दुर्बलाः इत्युक्ते कामक्रोधयुक्ताः अभिजनाः सन्ति चेत् दुर्बलाः भवन्ति तर्हि अस्माकं बलं नश्यति इति वो भी हमारे बल हैं विद्या अस्माकं बलम् अस्ति विद्या हमारे बल हैं अतः एव सद्विद्या प्राप्तव्या
यदि विद्या निर्बला अस्ति, दुर्बला अस्ति, विद्या दुर्बल है तो हमारा भी दुर्बल, वयमपि दुर्बलाः। अभिजनाः, आसपास के लोग, अभिजनाः सबलाः सन्ति चेत्, बल सहित है तो अस्माकमपि बलमस्ति। कामक्रोधयुक्ताश्चेत् वयमपि दुर्बलाः। मित्राणि सबलाश्चेत्, मित्र सबल होना चाहिए, तर्हि मित्राणि इत्युक्ते सन्मित्राणि भवेयुः, अच्छे मित्र होना चाहिए, वही बल है। अतः एव मित्राणि भवेयुः इति, मित्र होना चाहिए। तृतीयमस्ति चतुर्थं वृद्धिः। वृद्धिः, वृद्धिः इत्युक्ते तत्र समृद्धिः इत्यर्थः। क्षम्यतां आ, आ, क्षम्यतां अहं प्रथमः वदामि यत् बहवः दूरवाण्याः दर्शकः उद्योगी अस्ति, किमपि न दर्शयति तत् आम् आम् अस्तु। अधुना दर्शयामि, पश्यामि। अनन्तरं अधुना दृश्यते वा? उत्साहः आम् न दृश्यते। उत्साहः बलः एतयोः विषये उत्साहः मानसिकः स्थितिः अस्ति। अहम् इदानीं जागरितः अस्मि, शीघ्रं जागरितः अस्मि, अहम् उत्थातुं उत्साहं करोति। शक्तिः आवश्यकता अस्ति, तद् उत्साहः अस्ति। उत्तिष्ठन् साहाय्यं करोति, यत् उत्साहम् अस्ति। किन्तु बलः किमस्ति, अहं कार्यम् आरम्भं कर्तुं बलम् आवश्यकम् अस्ति। तदेव बलं नाम दैहिकम् अस्ति, उत्साहो नाम मानसिकम् अस्ति। मानसिकम् अस्ति। अस्तु, धन्यवादः। तत्र मनसा यदि शक्यते तर्हि बलं सम्पूर्णं प्रयुज्यते। उत्साहः अस्ति चेत् बलप्रयोगः पूर्णतया भवति। बलमस्ति चेदेव उत्साहः पूर्णफलं ददाति। यदि उत्साहः अस्ति, अत्युत्साहः इति वदन्ति खलु, उत्साहः अस्ति, अहं किं करोमि, पर्वतात् अथवा गृहस्य उपरिष्ठात् कूर्दनं करोमि, अहं सम्यक् भवामि इति तस्य उत्साहः अस्ति बालकस्य। अहं साहसं करोमि इति। किन्तु बलं नास्ति तस्य पादे, तस्य उत्साहः अस्ति, अहं कूर्दनं कृत्वा पादौ भूमौ संस्थाप्य, भूमि को पाँव को भूमि में रखकर मैं अहम स्वस्थः भवामि इति सः उत्साहेन गृहस्य उपरिष्ठात् कूर्दनं कृत्वा अन्येभ्यः जनेभ्यः प्रदर्शनं करोति अत्युत्साहेन। ओ, हम गृहाद ऊपरी कूर्दामि, मैं घर के ऊपर से कूद रहा हूँ, कुछ नहीं हो रहा है मुझे। एवं एकवारं द्विवारं त्रिवारं चतुर्वारं करोति, चतुर्थवारं किं भवति, तस्य बलं नश्यति, उसके पाँव का बल नष्ट हो जाता है। तृतीयवारं सर्वेपि प्रशंसां कुर्वन्ति, 3 बार प्रशंसा करते हैं। चतुर्थवारं अत्युत्साहं कृत्वा इतोपि उपरिष्टात् कूर्दनं करोति। he jump from more above, तत्र उपरिष्टात् कूर्दनं करोति, तदा बलं न भवति, तर्हि कार्यं न सिद्ध्यति इति। तत्र बल उत्साहयोः भेदं भवान् स्मृतवान्, सम्यक् अस्ति। बलानि कार्यान्नाय, तत्र विद्या अभिजन मित्राणि बलमस्ति, वृद्धि समृद्धि इति, सस्य समृद्धिः, धान्य समृद्धिः, आरोग्य समृद्धिः इत्यादि, तदपि बलमस्ति। सत्वम् इत्युक्ते शुद्धिः, प्यूरिटी, रियलनेस अथवा सत्वं। धनानि च, पैसे, धनं, विविधानि धनानि। तपः अपि बलमस्ति। अधुना आधुनिककाले बलं किमस्ति, अधुना चिन्तयामः, विद्या अस्ति वा, अस्तु, विद्यासङ्ग्रहः केनापि माध्यमेन आधुनिकविज्ञानमपि करोति। आधुनिकविज्ञान भी यन्त्रमाध्यमेन लाजिकल् दृष्ट्या बहु विद्याप्राप्तिं कर्तुं प्रयासं कुर्वन् अस्ति, सत्यं, तदपि बलमस्ति। अभिजनाः सम्यक् भवितुं प्रयासं कुर्वन्ति, अच्छा होने के लिए प्रयास करते हैं, अच्छे मित्र को बनाने के लिए प्रयास करते हैं। वृद्धिः अस्ति, सत्वम् अस्ति, धनानि सन्ति, तपः अस्ति वा इति चिन्तयामः चेत् नास्ति। दोषस्य निवारणार्थं तपः करणीयः, तदपि बलमस्ति।
यथा उपवासम् इति एकं तपः अस्ति। उपवासं करणं शरीर आरोग्य पुनः मनसः आरोग्यार्थं जपः ध्यानम् इत्यादि कर्तव्यं। तत् तपः नास्ति तर्हि बलं नास्ति। सहाय तपस्सहाय वीर्याणि सहाय वीर्याणि दैवञ्च दैवमपि बलमस्ति। दैवं नाम अस्माकं भाग्यं पूर्वतन कर्माणि पहले किया हुआ कर्म वह दैव होता है, वो भी एक बल होता है, तदपि एकं बलं भवति। तर्हि एवं वीर्याणि बलं अलग अलग प्रकार के वीर्य पुनः दशमं बलम् एवं दश बल इति महाभारते आपद्धर्मः इति एकं प्रकरणे एतत् आगच्छति। अबलस्य बलं राजा, जो अबल होता है अबलः अस्ति चेत् तस्य बलं राजा। बलस्य रुदितं बालस्य रुदितं बलं, छोटे बच्चों के रोना ही बल है। लघु बालकानां रोदनमेव बलमस्ति। अबलस्य बलं राजा बलं मूर्खस्य मौनन्तु, मूर्खस्य बलं मौनं। मूर्खः यदि वदति तर्हि सर्वं नष्टं भवति। अतः मूर्खः मौनेन तिष्ठति चेत् तस्य बलं भवति। अतः अस्माभिः सज्जनैः साकं ज्येष्ठजनैः साकं मौनेन भवितव्यम्। वयं मौनेन न भवामः, मूर्खाः भवामः। सज्जनानां सविधे ज्येष्ठानां सविधे अथवा तेषां सविधे वयं किं कुर्मः, बहु भाषणं कुर्मः, बहुत बात करते हैं। तर्हि किं भवति, अस्माकं सर्वं बलं नश्यति। बलं मूर्खस्य मौनं तु तस्करस्य अनृतं बलम, चोर का झूठ ही बल होता है। तस्करस्य अनृतं बलम। अपि च क्षत्रियाणां बलं युद्धं, क्षत्रियाणां बलं युद्धं भवति। युद्धं यथा करोति तथा तस्य बलं वर्धते। युद्धमेव न करोति, केवलम् अस्ति चेत् तस्य बलं न वर्धते। क्षत्रियाणां बलं युद्धं व्यापारश्च बलं विशां, वैश्याणां बलं व्यापारः भवति। भिक्षा बलं भिक्षुकाणां भिक्षा एव बलमस्ति। यद् भिक्षायां लभ्यते, भिक्षा में जो मिलता है वही भिक्षुकाणां बलमस्ति। तेनैव तेषां जीवनं, तेषां बलमस्ति। भिक्षुकाणां बलं भिक्षा। किमर्थं भैक्ष्याचरणं भारते निषिद्धं नास्ति, किन्तु सर्वेषां कृते तत्तु न उच्यते। भिक्षा आचरण, यथा बेग्गिंग इति वदन्ति खलु, बेग्गिंग इति तत्तु सर्वेषां कृते न उच्यते। यः गृहस्थः अस्ति सः कार्यं कुर्यात्, उद्यमेन एव कार्यं करणीयं, सः भिक्षाचरणं न कुर्यात्। ब्रह्मचारी पुनः सन्यासी द्वयोः कृते भिक्षाचरणस्य, भिक्षा मांगने का अधिकार तत्र उक्तं। तस्यापि नियमाः भवन्ति भिक्षायामपि, किन्तु तस्यैव दुरुपयोगः आधुनिककाले भवति। भिक्षाबलं भिक्षुकाणां शूद्राणां विप्रसेवनं, शूद्राणां विप्रसेवनं। विप्रः इत्युक्ते शूद्राः सन्ति चेत् ब्राह्मणस्य सेवनमेव तेषां बलं भवति। अत्र किम् अस्ति इति ज्ञातव्यं। शूद्रः नाम कः, शूद्र नाम अर्थ क्या है। ब्राह्मण विप्रसेवनम् इति किमर्थम् उच्यते, तस्य कृते अन्यत् बलं नास्ति, एतेषां सेवा एव बलमस्ति इति उच्यते। तस्य आशयं ज्ञातव्यम्। हरौ भक्तिर् हरेर्दास्यं। वयमपि यथा बहुषु विषयेषु शूद्रवत् भवामः। उदाहरणार्थम अस्माकं शिरः ब्राह्मण, एक शरीर में हमारे सिर जो होता है वह ब्राह्मण होता है, हमारा पांव जो होता है वह शूद्र होता है। अस्माकं पादं निरंतरं शिरसः सेवां करोति खलु, उसके सेवा में दूर दूर तक वह खुद तकलीफ को उठाता है, यह सेवा करता है। तस्य रक्षार्थं, विद्या रक्षार्थं, संपूर्ण शरीर रक्षार्थं। यदि पादं वदति अहं न गच्छामि, शिरः अस्ति खलु, तव कार्यमस्ति, त्वं करोतु, गच्छतु इति वदति चेत् न। तत्र यथा शरीरे ब्राह्मणांगम, शिरः ब्राह्मणांगम इति उच्यते। ब्राह्मण के अंग मतलब हमारे सभी के शरीर में ब्राह्मणांग शिर होता है। क्षत्रिय अंगम बाहु भवति, वैश्यांगम ऊरु, हमारे ऊरु इत्युक्ते किं वदन्ति, झांग, हमारे झांग ही
वैश्याङ्गः शूद्राङ्गः भवति पादः इति। प्रत्येकस्मिन् प्राणो एते अङ्गाः भवन्ति। प्रत्येक शरीर में ब्राह्मण वैश्य क्षत्रिय शूद्र होते हैं। प्रत्येकस्मिन् पदार्थे भवन्ति। पक्षिणी तत्र चातुर्वर्ण्यं भवति। पक्षियों में चातुर्वर्ण्य होता है, प्राणियों में चातुर्वर्ण्य होता है, पत्थरों में चातुर्वर्ण्य होता है। ब्राह्मण शिला, क्षत्रिय शिला, वैश्य शिला, एतत् स्वभावानुगुणम् एतद् उक्तमस्ति। चतुर्वर्णं नाम किमपि तत्र समाजं विखण्डयितुं कृतं जाति पद्धतिः इति नास्ति। तस्य विज्ञानम् एकमस्ति, तदनुगुणम् अनुसृतम् अस्ति। यदि तद् विज्ञानं जानीमः, सर्वं विज्ञानं नष्टं जातम् अस्ति आधुनिककाले। ब्राह्मणाः न ब्राह्मणाः, क्षत्रियाः न क्षत्रियाः इति सञ्जातम् अस्ति। केऽपि किमपि शुद्धं ब्राह्मण्यम् इति नास्ति। तर्हि तत्सेवनं कथं कुर्वन्ति अन्ये जनाः इत्यपि प्रश्नः भवति। शूद्राणां विप्रसेवनं हरौ भक्तिर्हरेर्दास्यम्। हरि में भक्ति में, हरि दास्य में वैष्णवानां बलम। दासी ही वैष्णवों के बल है। हिंसा बलम खलानांच, खल दुष्टानां हिंसा एव बलम। हिंसया एव तेषां बलम वर्धते। 4 लोगों को थपार मार दिया तो उसका उत्साह बढ़ गया। एवं तपस्या च तपस्विना, तपस्वियों का तपस्वी तप ही बल है। बलम वेशश्च वेश्यानां, वेश्याओं का बल है वेश। वेश्या इत्युक्ते जो स्त्री तत्र वेश्यावृत्तिं करोति, स तस्याः वेषः, सुन्दरवेषः बलं तेषां भवति। योषितां यौवनं बलं, योषितां यौवनं बलं। बलं प्रतापो भूपानां, भूपानां प्रतापः, राजानां प्रतापः बलं। बालानां रुदितं बलं। सतां सत्यं बलं, सज्जनों के बल सत्य ही है। अतः एव सज्जनाः सर्वदा सत्यमेव वदन्ति। अतः सज्जनाः भवितुम् इच्छन्ति तर्हि सत्यं वक्तव्यं। मिथ्या वदन्ति चेत् सज्जनाः न भवन्ति, दुर्जनाः भविष्यन्ति। अतः सतां सत्यं बलं, सज्जनों के लिए सत्य ही बल है। मिथ्या बलम अवासताम, मिथ्या बलम बलमेव असताम, असज्जनों के लिए झूठ ही बल होता है। इसीलिए वह झूठ ही कहते रहते हैं, झूठ ही कहने का आदत बनाए रखते हैं। असताम बलम मिथ्या बलम, अतः झूठ बोलने से ही वह वैसे ही रहते हैं, इसीलिए वही बोलते हैं। अतः सताम सत्यम बलम, अतः एव सत्यम वक्तव्यम। सत्यम वक्तुं मिथ्या वक्तुं भयं प्राप्तव्यं। मिथ्या उच्यते चेत् अस्माकं भयं न भवति, धैर्यं भवति। मिथ्या कथनेन, मिथ्या कथनेन किमपि सम्यक् भवति इति वयं चिन्तयामः। अतः सतां सत्यं बलम्। अनुगानाम् अनुगमः, एवं बहु अस्ति। एतत् सर्वं एकवारं पुनः चिन्तयामः। एतत् ब्रह्मवैवर्ते पुराणे शान्तिर्बलञ्च भूपानां, एवं बहु अस्ति बलस्य विषये। तत्र गरुड तत्र ब्रह्मवैवर्ते पुराणे अस्ति। एतत् ब्रह्मवैवर्तपुराणम्। एतादृशम् अमूल्यं ग्रन्थं वयं त्यजामः, न पठामः इत्येव अस्माकं भारतीयानां दौर्भाग्यमस्ति। एतस्य न पठनेन एव सर्वत्र विरुद्ध आचरणानि सन्ति। सच्चिन्तनं नास्ति। तत्तु अस्माभिः अग्रे नेतव्यमस्ति। सच्चिन्तनं समाजे समाजे, ग्रामे ग्रामे, गृहे गृहे एतादृशं चिन्तनं भवेत्। वयं सद्विचाराणि वदामः, सद्विचारम् आदौ अस्माकं हृदये स्थापयामः चेत् कोऽपि भवतु सम्यक् भविष्यति। अस्माकं गृहं सम्यक् भविष्यति। हम ठीक होंगे तो हमारा घर ठीक होगा, हमारे समाज ठीक होगा, एवं सर्वं सम्यक् भवति। अतः निरन्तरं चिन्तनं वयम् एतादृशं कुर्मः इति स्मृत्वा विरमामि अत्रैव। बहु समयः स्वीकृतः, किन्तु ममापि उत्साहः भवति एतादृशं विषयाः सन्ति चेत्। सतां सत्यं बलं, सज्जनों के सत्य ही बल होता है। एवं अस्तु, भवतु अत्र समापयामि। श्रीकृष्णार्पणम्। एतत् सर्वं कण्ठस्थं भवेत्, कंठ में रहना चाहिए, बुद्धि में रहना चाहिए। एतादृशम् अमूल्यं कुत्र लभ्यते? बुद्धौ एव भवितव्यमस्ति। अस्तु, वदन्तु किमपि वक्तुं। किसमें से पढ़ रहे थे वो? एतत्तु अहम् एकं टूल् उपयोगं करोमि।
अष्टाध्यायी.in इति एकं आ, टूल् अस्ति आम् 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 इंटरनेट मध्ये। अष्टाध्यायी.in मध्ये अहम बल इति शब्दम अन्विष्टवान। डिक्शनरी में मैं बल शब्द को ढूंढा। उसमें एक कोश है शब्द कल्पद्रुमः इति एकः डिक्शनरी अस्ति, उसका पुस्तक भी मिल सकता है। वो बहुत मोटा होगा, किंतु ये तो इंटरनेट में ढूंढना बहुत आसान होगा। बल शब्द को ढूंढा, उसमें शब्द कल्पद्रुम कोश में एक विस्तार रूप से बल के विषय में क्या क्या उल्लेख, किस किस पुराण में क्या क्या है, उसमें जो जो मुख्य मुख्य चीज है उसको यहाँ दिए हैं। ओके अच्छा उसको मैं पढ़ रहा हूँ। हम्म, तत्र पापम बलम पातकानाम, पातकियों को पाप बल है। सुभक्तानाम हरिर्बलम, सुभक्त अच्छे लोगों का हरि ही बल है, एवं अच्छे भक्तों का एवं बलस्य विषय बहु अस्ति। ऐसे बहुत सारे कोश हैं, जैसे शब्द कल्पद्रुमः, वाचस्पत्यम, पदार्थ कौस्तुभः, आप्टे संस्कृत इंग्लिश कोश, मिनियर विलियम्स संस्कृत इंग्लिश डिक्शनरी, आप्टे संस्कृत हिंदी डिक्शनरी एवं तत्र भिन्न भिन्न कोशाः सन्ति। अलग अलग डिक्शनरी हैं, उसमें इस कोश से मैं लेकर पढ़ रहा हूँ। अस्तु भवतु, अद्य समापयामि, बहु समयः जातः। समापयामि। श्रीकृष्णार्पणमस्तु। कायेन धन्यवादः। वाचा मनसेन्द्रियैर्वा धन्यवादः। बुद्ध्यात्मना वा प्रकृते धन्य- स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। श्रीकृष्णार्पणमस्तु।